आशङ्के तव मन्दहासलहरीम् अन्यादृशीं चन्द्रिकाम् एकां प्रेषकुटुम्बिनी प्रतिपदं यस्याः प्रभासङ्गमे वक्षोजाम्बुरुहेन ते रचयतः काञ्चीदशां कौड्मलीम् आस्याम्भोरुहमम्ब किं च शनकैः आलम्भते पुल्लताम्। आस्तीर्णाधरकान्तिपल्लवचये पातं मुहुर्जग्मुषी मारद्रोहिणि कन्दलस्मरशर ज्वालावलिं व्यञ्जति। निन्दन्ति घनसारहारवलय ज्योत्स्ना मृणालानि ते कामाक्षि स्मितचातुरी विरहिणी रीतिं जगाहेतराम्। सूर्यालोकविधौ विकासमधिकं यान्ति हरन्ति तमः सन्दोहं नमतां निजस्मरणतो दोषाकरद्वेषिणी। निर्यान्ति वदनारविन्दकुहरान् निर्धूतजाढ्या नृणां श्रीकामाक्षि तव स्मितद्युतिमयी चित्रीयते चन्द्रिका। कुण्ठी कुर्युरमी कुबोधघटना अस्मन्मनोमाथिनी श्रीकामाक्षि शिवङ्करास्तव शिवे श्रीमन्दहासाङ्कुराः। ये तन्वन्ति निरन्तरं तरुणिम स्तम्भेरमग्रामणि कुम्भध्वन्द्वविडम्बिनी स्तनतटे मुक्ताकुथाडम्बरम्। प्रेङ्खन्तः शरदम्बुदा इव शनैः प्रेमानिलैः प्रेरिताः मज्जन्तो मदनारिकण्ठसुषमा सिन्धौ मुहुर्मन्थरम्। श्रीकामाक्षि तव स्मितां शुनिकराः श्यामायमानश्रियो नीलाम्भोधरनैपुणीं ततयितो निर्निद्रयन्त्यञ्जसा। व्यापारं चतुराननैकविहृतौ व्याकुर्वती कुर्वती रुद्राक्षग्रहणं करेण सततं वागोर्मिकल्लोलिता। उत्फुल्लं धवलारविन्दमधरी कृत्य स्फुरन्ती सदा श्रीकामाक्षि सरस्वती विजयते त्वन्मन्दहासप्रभा। कर्पूरद्युतितस्करेण महसा कल्माषयत्याननं श्रीकाञ्चीपुरनायिके पतिरिव श्रीमन्दहासोऽपि ते। आलिङ्गत्यतिपीवरां स्तनतटीं बिम्बाधरं चुम्बति प्रौढं रागभरं व्यनक्ति मनसो धैर्यं धुनीतेतराम्। वैषद्येन च विश्वतापहरण क्रीडापटीयस्तया पाण्डित्येन पचेलिमेन जगतां नेत्रोत्सवोत्पादने। कामाक्षि स्मितकन्दलैस्तव तुलाम् आरोढुमुद्योगिनी ज्योत्स्नासौ जलराशिपोषणतया दूष्यां प्रपन्ना दशाम्। लावण्याम्भुजिनी मृणालवलयैः शृङ्गारगन्धद्विप ग्रामण्यश्रुतिचामरै तरुणिम स्वाराज्यतेजोऽङ्कुरैः। आनन्दामृतसिन्धुवीचिपृषतैः आस्याब्जहंसैस्तव श्रीकामाक्षि मथानमन्दहसितैः मत्कं मनः कल्मषम्। उत्तुङ्गस्तनमण्डली परिचलन् माणिक्यहारच्छटा चञ्चच्छोणिमपुञ्जमध्यसरणिं मातः परिष्कुर्वती या वैदग्ध्यमुपैति शङ्करजटा कान्तारवाटी पतत् स्वर्वापी पयसस्मितद्युतिरसौ कामाक्षि ते मञ्जुला। सन्नामैकजुषा जनेन सुलभं संसूचयन्ती शनैः उत्तुङ्गस्य चिरादनुग्रहतरोर् उत्पश्यमानं फलं प्राथम्येन विकस्वरा कुसुमवत् प्रागल्भ्यमभ्येयुषी कामाक्षि स्मितचातुरी तव मम क्षेमङ्करी कल्पताम्। धानुष्काग्रसरस्य लोलकुटिल भ्रूलेखया बिभ्रतो लीलालोकशिलीमुखं नववयः साम्राज्यलक्ष्मीपुषः जेतुं मन्मथमर्धिनं जननि ते कामाक्षि हासस्वयं वल्गुर्विभ्रमभूभृतो वितनुते सेनापतिप्रक्रियाम्। यन्नाकम्पतकालकूटकबली कारे चुचुम्बेन यत् ग्लान्या चक्षुषिरूषिता नलशिखे रुद्रस्य तत्तादृशं चेतो यत्प्रसभं स्मरज्वरशिखी ज्वालेन लेलिह्यते तत्कामाक्षि तव स्मितांशुकणिका खेलाभवं प्राभवम्। सम्भिन्ने वसुपर्वलोकतटिनी वीचीचयैर्यामुनैः सम्मिश्रेव शशाङ्कदीप्तिलहरी नीलैर्महानीरदैः कामाक्षि स्फुरिता तव स्मितरुचिः कालाजनस्पर्धिना कालिम्ना कचरोचिषा व्यतिकरे काञ्चीदशामश्नुते। जानीमो जगदीश्वरप्रणयिनी त्वन्मन्दहासप्रभा श्रीकामाक्षि सरोजिनीमभिनवाम् एषा यतः सर्वदा आस्येन्धोरवलोकने पशुपतेः अभ्येति सम्फुल्लतां तन्द्रालुस्तदभाव एव तनुते तद्वैपरीत्यक्रमम्।